नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितम् तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोऽयेऽपि स्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदन सदा प्रह्लादवन्दितः नृसिंहः पातु मे कङ्कं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षवक्षः कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिः ब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यनां मन्त्राणां गुह्यरूपधृक् मनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभारहत्तयोर्यसौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनु महोग्रपूर्वतः पातु महावीराग्रजो यज्ञितः महाविष्णु दक्षिणे तु महाजालस्तु नैऋतौ पश्चिमे पातु सर्वेषो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यं सौम्यां भूषणविग्रहः
ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूतविशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणं परणम् रोचवाकारपट्टे वा कवचं लिखितं शोकं करमूलयच्युतं येन सिद्धिः हरं न सिद्धयः नीलास्वरमनश्शेषसन् सहीव संयममि ईकुसञ्चं द्विसञ्च आयं तटे नेतुवनरः सर्वमङ्गलमाङ्गल्यं भुक्तिं गुप्तिं च विन्दति कोटिं च दिसहस्रालिपटे क्षुत्थापणाम्बणा नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितम् तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोयेऽपि स्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदन सदा प्रह्लादवन्दितः
शोभितभुजो नृसिंह पातु मे भुजौ करौ मे देव वरदो नृसिंह पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरि मध्यं पातु हिरण्याक्षवक्ष कुक्षिविदारणः नाभिं मे पातु हरिः स्वनाभि ब्रह्म संस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यनां मन्त्राणां गुह्यरूपधृक् मनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभारहत्तयोर्यसौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनु महोग्रपूर्वतः पातु महावीराग्रजो यज्ञितः महाविष्णु दक्षिणे तु महाजालस्तु नैऋतौ पश्चिमे पातु सर्वेषो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यं सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूतविशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणपरणम् रोचवाकारपट्टे वा कवचं लिखितं शोकं करमूलयच्युतं येन सिद्धिः हरन्नसिद्धयः नीलास्वरमनश्शेषसन् सहीव संयमनी ईकुसञ्चं द्विसञ्च आयं पटे नेतुवनरः सर्वमङ्गलमाङ्गल्यं भुक्तिं गुप्तिं च विन्दति कोटिं च दिसहस्रालिपटे क्षुद्रापणाम्बणा नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं
लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितम् तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भव सर्वगोऽयेऽपि स्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदन सदा प्रह्लादवन्दितः नृसिंहः पातु मे कङ्कं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षवक्ष कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिः ब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यनां मन्त्राणां गुह्यरूपधृक् मनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभारहत्तयोर्यसौ नृकेसरी सुरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनु महोग्रपूर्वतः पातु महावीराग्रजो यज्ञितः महाविष्णु दक्षिणे तु महाजालस्तु नैऋतौ पश्चिमे पातु सर्वेशो दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यं सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्योर्मृत्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठेन्नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोत्यसंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवे भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवरणम् वृश्चिकोरगसम्भूतविशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणं
रहितं शोकं प्ररमोलयच्युतं येन सिद्धिः हरं न सिद्धय सर्वमङ्गलमाङ्गल्यं भुक्तिं गुप्तिं च विन्दति कोटिंशदि सहस्रालिपते क्षुत्थपणाम्बणा नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितम् विवृतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितम् चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्कं रत्नकेयूरमुद्रितम् तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौलिस्थस्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितम् स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोयेऽपि स्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरिर्मुनिवर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहो रसनां मम वक्त्रं पात्विन्दुवदन सदा प्रह्लादवन्दितः नृसिंहः पातु मे कङ्कं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षवक्ष कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिः ब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यनां मन्त्राणां गुह्यरूपधृक् ऊरु मनोभवः पातु जानुनी नररूपधृक् जङ्घे पातु धराभारहत्तयोर्यसौ नृकेसरी सुरराज्यप्रदः पातु पादौ
सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनु महोग्रपूर्वतः पातु महावीराग्रजो यज्ञितः महाविष्णु दक्षिणे तु महाजालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यं सौम्यां भूषणविग्रहः ईशान्या